कर्मारम्भे श्रेष्ठं प्रणम्य श्रीलक्ष्मीनारायणदेवतानां माङ्गल्यस्मरणपूर्वकम् श्रीमहाविष्णुनारायणलक्ष्मीनारायणदेवतानामस्मरणम् वैकुण्ठाधिष्ठात्र महाविष्णुनारायणगरुडध्वज शङ्खचक्रगदा पद्मायुक्तानामस्त्रशस्त्रदिव्यास्त्रदिव्यायुद्धधारिता अनंत ब्रह्मांड परिपालन महाविष्णुनारायण देवतानामस्मरणम् कैलासाधिष्ठात्र देवतानाम् उमामहेश्वर पर्यन्त श्री नंदीश्वर वृषभध्वज महारुद्र एकादश महारुद्र देवतानां कृपा संरक्षणादि भक्त्यादि फल प्राप्त्यर्थे श्री शाम्ब सदाशिवाशुतोष महारुद्रामरनाथ हरिहर महादेव पशुपतिनाथ मृत्युंजय नीलकंठेश्वर महारुद्र देवतानामस्मरणम् श्री स्वर्गलोकाधिष्ठात्र देवतानां सची पुरंदर पर्यन्त इंद्र इंद्राणि देवतानाम कृपा स्मरणपूर्वकम् ऐरावतध्वज महा इंद्र देवतानाम स्मरणम् ऐरावतध्वज अस्त्रशस्त्र दिव्यास्त्र दिव्य आयुधधारिता वज्र महावज्रधारित महा इंद्र देवतानां कृपा संरक्षणादि फल प्राप्तिः अमृतकलशधारित देवतानां धनवन्तरी देवतानां पर्यन्त हयग्रीव कृपा संरक्षणादि तेजैश्वर्यादि अभिवृद्धिः सप्तर्षि पत्नीनां वसिष्ठरुन्धति पर्यन्ता अत्र्यंशुया देवीनां कृपा संरक्षणादि तेजैश्वर्यादि अभिवृद्धिः श्री महागणेश रिद्धि बुद्धि सहित श्रीमन्महागणाधिदेवतानाम कृपा मांगल्य स्मरणम् हरि ओम मा पुनस्तवादित्यारुधरावासावाहासामेन्धातां पुनर्ब्रह्माणो वासुनैताजज्ञैः धृतेन तवान्तां वां भर्धाय शवासत्याः सन्तो जजमानशिय कामाः तद्विष्णोः परमं पदघो सदा पश्यन्ते सूरयः देवी वाचक्षोरातधं एदं विष्णुर्भे चक्रमे त्रेधानि दधे पदं सामूढामसि स्वाहा त्रीणि पदाभ्ये चक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन्ना नमः शम्भवाय च मयोद्भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृतात् नमस्ते रुद्रमन्यव उतोत इघवे नमः बाहुभ्यामुदते नमः जाते रुद्र शिवा तनूरघोरा पापकाशिने तयानस्तन्वासन्तमया गिरिशन्।